येनाक्षर समां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। प्रथमः अंशः बहुभिः बहुधा पृष्टं ह्यस्तनपरीक्षायाः उत्तराणि पुनश्च अन्या परीक्षा अत्र कोर्स् पेज् मध्ये उपलभ्यते। प्रायः सर्वैः परीक्षायां सम्यगेव कृतम् अस्ति। तत्र लघुपरीक्षा इति अस्ति अध्यायसङ्क्षेपानन्तरं, तत्र गच्छन्ति चेत् परीक्षाद्वयमपि लभ्यते। 1A 1B इति परीक्षाद्वयम् आसीत्, ये प्रातःकाले कृतवन्तः, अन्ये ये सायङ्काले कृतवन्तः। अन्यत् पत्रं द्रष्टुमिच्छन्ति चेत् अत्र साक्षात् फार्म् द्वारा पुनः अभ्यासं कृत्वा तत्र अङ्कान् प्राप्तुमपि शक्नुवन्ति, अथवा अत्र PDF रूपेण प्रश्नपत्रमस्ति, तद्द्रष्टुम् अर्हन्ति। उत्तराणि अपि अत्र आरोपितानि सन्ति। प्रायः सर्वाणि उत्तराणि ज्ञातानि एव तत्रैव। प्रश्नद्वयस्य विषये एव वक्तुमिच्छामि, बहूनां यत्र प्रायः सन्देहः आसीत्। अत्र आकारस्य कति भेदाः इति एकस्मिन् पत्रे, ऊकारस्य कति भेदाः इति अपरस्मिन् पत्रे आसीत्। बहुभिः तत्र 18 इति चितम्। तत्र एतद् ज्ञातव्यं, यदा आ इति वदामः अथवा ऊ इति वदामः तत्र दीर्घः इति स्पष्टं ज्ञायत एव। तर्हि दीर्घस्य कति भेदाः इत्येव प्रश्नस्य आशयः। अ इति केवलम् उच्यते चेत् तस्य 18 प्रभेदाः सन्ति, किन्तु आ इति यदा दीर्घः स्पष्टम् उच्यते, दीर्घस्य कति भेदाः इत्येव प्रश्नः। तत्र उदात्तानुदात्तस्वरिताः, तेषाम् अनुनासिक अननुनासिकप्रभेदाः आहत्य 6 इत्येव उत्तरम्, 18 इति न। आकारस्य वा ऊकारस्य वा उभयत्रापि समानम्। अपरः एकः प्रश्नः बहुभिः तत्र इण् प्रत्याहारस्य विषये। वर्गे अपि मया उक्तमासीत्, पुनः प्रश्नोत्तरेषु अपि उक्तमासीत्, इण् प्रत्याहारः व्याकरणे सर्वदा परणकारेण एव क्रियते। अण् इत्यत्र प्रत्याहारद्वयमस्ति, एकस्मिन् सूत्रे प्रथम द्वितीयनकारेण क्रियते, प्रायः प्रथमणकारेण अण् इति प्रत्याहारः तत्र विकल्पः अस्ति, इण् प्रत्याहारे तु नास्ति। इण् प्रत्याहारः सर्वदापि लण् पर्यन्तं गच्छति, अतः हकारः इण् इत्यत्र अन्तर्भवति। यदि इण् इति अत्र चितं स्यात् तर्हि सः दोषः, यतोहि हकारः इण् प्रत्याहारे अन्तर्भवति। एतद्वयमेव वदामि। अन्ये ये प्रश्नाः तत्र उत्तराणि पश्यन्तु, सर्वेषां प्रश्नानां तत्र उत्तराणि सन्ति, तत्र यत्र अपेक्षितं तत्र किञ्चित् विवरणमपि अस्ति। इदानीं द्वितीयाध्यायस्य प्रारम्भं कुर्मः, यत्र संज्ञाप्रकरणस्य उत्तरार्धः अस्माभिः अधीयते। एतावता यदधीतं तत् संज्ञाप्रकरणस्य पूर्णभागः न, पूर्वतनभागः अधीतः। इदानीम् अग्रे पश्यामः। तत्र गत अध्याये वयं माहेश्वरसूत्राणि ज्ञात्वा, इत् संज्ञायाः विषये, प्रत्याहाराणां च विषये ज्ञात्वा स्वरविभागं दृष्टवन्तः, स्वराणां कति प्रभेदाः सन्ति इत्यादि। अस्मिन् अध्याये वर्णानां विषये इतोपि केचन बहुमुख्याः अंशाः अस्माभिः अधीयन्ते। वर्णोत्पत्तिस्थानानि, आभ्यन्तरप्रयत्नाः, बाह्यप्रयत्नाः, सवर्णसंज्ञा,
सवर्णग्रहणं संहिता संयोगः पदम् इत्येवं षट् खण्डाः अस्मिन् अध्याये भवन्ति। किं किं जानीमः अत्र इति चेत्, संस्कृतभाषायाः वर्णाः कथम् उत्पद्यन्ते, तत्र उत्पत्तिस्थानानि कानि भवन्ति इति, ततः वर्णानाम् उत्पत्तौ प्रयत्नः अपि अस्ति। तत्र प्रयत्नः द्विविधः भवति, आभ्यन्तरप्रयत्नाः एवं बाह्यप्रयत्नाः इति, तेषां विषये जानीमः। एतत् सर्वं किमर्थं जानीमः इति चेत्, सवर्णम् इति काचित् संज्ञा अस्ति, यथा इत् इति संज्ञा, अनुनासिकः इति संज्ञा, एवं सवर्णम् इति संज्ञा व्याकरणे उपयुज्यते। सवर्णदीर्घसन्धिः इत्यादि बहु प्रसिद्धं। सवर्णं नाम किम् इति ज्ञातुं तत्र स्थानानां प्रयत्नानां ज्ञानम् अपेक्ष्यते, अतः तानि अधीत्य सवर्णसंज्ञा का, प्रत्येकं वर्णस्य के सवर्णाः भवन्ति इति जानीमः। सवर्णग्रहणम् इति कश्चिद् अंशः अस्ति, सवर्णसंज्ञा भिन्ना, सवर्णग्रहणं भिन्नं, तस्य विषये अपि जानीमः। अन्ते तिस्रः संज्ञाः सन्ति, संहिता संयोगः पदम् इति, तत्र कः अर्थः व्याकरणशास्त्रानुगुणं, तत्र किं सूत्रम् इत्यपि वयं पश्यामः। यथा गत अध्याये अस्माभिः मङ्गलश्लोकानाम् एवं माहेश्वरसूत्राणाम् अभ्यासः कृतः, तत्र सर्वेषां कण्ठस्थं स्याद् इति आशासे। अस्मिन् अध्याये स्थानयत्नविवेकः, स्थानानां विषये प्रयत्नानां विषये एतानि सूत्राणि न, किन्तु तत्र वाक्यानि सिद्धान्तकौमुद्याम् अपि सन्ति, लघुसिद्धान्तकौमुद्याम् अपि सन्ति। शिक्षाग्रन्थानाम् आधारेण वर्णानां स्थानं यत्नं च ज्ञातुं कानिचन वाक्यानि तस्य तत्र दीयन्ते ग्रन्थे। तानि वाक्यानि कण्ठगतानि चेत् बहु सुलभं भवति तत्र सवर्णसंज्ञायाम्। अन्यत्र यदा वयं सन्धीन् प्रविशामः, तत्र झटिति परस्पर तुलना कर्तव्या भवति, किं स्थानं, कः प्रयत्नः इत्यादि सम्यक् ज्ञायते चेत् सन्धीनां ज्ञानं बहु सुलभं भवति। अतः एतेषां वाक्यानां कण्ठस्थीकरणं कर्तुं प्रयत्नं कुर्मः। अत्रापि ध्वनिमुद्रणानि सन्ति, एतदपि दर्शयितुम् इच्छामि। अत्र कोर्स् पेज् तत्र द्वितीयाध्यायस्य सामग्री अपि आरोपिता अस्ति, तत्र गत्वा सो अध्यायः द्वितीयः अध्यायः इत्यत्र गच्छन्ति चेत् तत्र हेण्ड् औट् अस्ति PDF रूपेण, यथा गत अध्यायस्य दत्तमासीत्। तत्र टिप्पणीं स्वयं लेखितुम् इच्छन्ति चेत् एतत् स्वीकर्तुम् अर्हन्ति। टिप्पणीलेखनं मास्तु, केवलं स्लैड्स् एव इच्छन्ति चेत् तदपि अस्ति। गृहपाठाः, सर्वेषां खण्डानां गृहपाठाः पृथक् लभ्यन्ते, तत्रैव मौखिकाभ्यासस्य लिखितरूपम् अपि अस्ति, ध्वनिरूपम् अपि अस्ति। अतः श्रुत्वा एतत् सर्वैः डौन्लोड् कर्तुं शक्यते। कृपया, मया इदानीमेव प्रायः 10-15 ईमेल्स् प्राप्तानि सन्ति, कुत्र कुत्र इति, सर्वं सर्वदा अत्रैव लभ्यते। सो देर् इस् नो अदर् प्लेस् फार् यू टु लुक् फार्, एव्रिथिङ्ग् इस् आल्वेस् अवेलेबल् इन् द कोर्स् पेज्। प्लीस् सैन् इन्, make sure you have taken the course. So this button should be blue. If this is red, just click on it once so that it turns blue, and then scroll down and click on any lesson to access the materials. There is no other reply to any question asking where can I get this. Everything is always available here. Okay, so one of the student Shri Raghavendra, he has also compiled a spreadsheet where you will have all the links in one place, so you can use that also. So please make use of these and get the materials as and when you want.
इदानीम् अहम् एकवारं पाठयामि, रमा भगिनी अनुवदति वा? अकूह विसर्जनीयानां कंठः, रमा भगिनी? One minute, I'm just putting the speaker. Akuha visarjaniyanam kantaha. Ichu yashanam talu. Ichu yashanam talu. Ichu yashanam talu. Rtu rashanam murdha. Rtu rashanam murdha. Rtu rashanam murdha. Litu lasanam dantaha. Litu lasanam dantaha. Litu lasanam dantaha. So please correct it in if you have taken the printout already. This has to be l and not lr. Okay, swaraha. Litulasanam dantaha. Litulasanam dantaha. Litulasanam dantaha. U pu upadmaniyanam oshtau. U pu padmaniyanam oshtau. U pu padmaniyanam oshtau. Nyamangananam nasikacha. Nyamangananam nasikacha. Nyamangananam nasikacha. Edaito kantathalu. Edaito kantathalu. Edaito kantathalu. Odauto kanthoshtam. Odauto kantoshtam. Odauto kantoshtam. Vakarasya dantoshtam. Vakarasya dantoshtam. Vakarasya dantoshtam. Jihvamuliyasya jihvamulam. Jihvamuliyasya jihvamulam. Jihvamuliyasya jihvamulam. Nasikanusvarasya. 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 Yatnah dvidha. Yatnah dvidha. Yatnah dvidha. Abhyantarah bahyah cha. Abhyantarah bahyah cha. Abhyantarah bahyah cha. Abhyantar prayatna panchadha. Abhyantar prayatna panchadha. Abhyantar prayatna panchadha. Sprishta ishat sprishta ishat vivrita vivrita samvrita bhedat. Sprishta ishat sprishta ishat vivrita vivrita samvrita bhedat. Sprishta ईषत् स्पृष्ट ईषत् विवृत ईषत् स्पृष्ट ईषत् विवृत विवृत संवृत भेदात् तत्र स्पृष्टं प्रयतनं स्पर्शानां तत्र स्पृष्टं प्रयतनं स्पर्शानां तत्र स्पृष्टं प्रयतनं स्पर्शानां ईषत् स्पृष्टं अन्तस्थानां ईषत् स्पृष्टं अन्तस्थानां ईषत् स्पृष्टं अन्तस्थानां ईषद् विवृतं ऊष्मणां ईषद् विवृतं ऊष्मणां ईषद् विवृतं ऊष्मणां विवृतं स्वराणां विवृतं स्वराणां विवृतं स्वराणां ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं
ह्रस्वस्य अवर्णस्य प्रयोगे संवृतम्, ह्रस्वस्य अवर्णस्य प्रयोगे संवृतम्, प्रक्रियादशायान्तु विवृतमेव, प्रक्रियादशायान्तु विवृतमेव, प्रक्रियादशायान्तु विवृतमेव, बाह्यप्रयत्नस्तु एकादशधा, बाह्यप्रयत्नस्तु एकादशधा, बाह्यप्रयत्नस्तु एकादशधा, विवारसंवारः, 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 श्वासोनादः, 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 घोषो अघोषः, घोषो अघोषः, घोषो अघोषः, उघोषो घोषः, घोषो घोषः, अघोषः, घोषो घोषः, घोषो अल्पप्राणो महाप्राणः, अल्पप्राणो महाप्राणः, अल्पप्राणो महाप्राणः, उदात्तोऽनुदात्तस्वरितश्चेति, उदात्त अनुदात्तस्वरितश्चेति, उदात्त अनुदात्तस्वरितश्चेति, अत्र यद्यत् दत्तमस्ति तत् सामान्यतः संधिं विगृह्य दत्तमस्ति. फॉर ईज ऑफ रीडिंग वी हैव स्प्लिट इट सो दैट द वर्ड्स आर क्लियर, बट एज यू प्रैक्टिस एज यू मूव अहेड यू कैन मेक द संधिज एंड रीड. से विवार संवार श्वासो नादो घोषो घोषो अल्प प्राणो महाप्राण उदात्तो अनुदात्त स्वरितश्चेति, दैट इज हाउ इट विल बी. But it's okay. I mean, for beginners to practice it separately. As we read the sandhis, you will be able to do the sandhi and read it. Kharah vivarah shvasah aghoshascha. Kharah vivarah shvasah aghoshascha. Kharah vivarah shvasah aghoshascha. हशः संवाराः नादाः घोषाश्च, हशः संवाराः नादाः घोषाश्च, हशः संवाराः नादाः घोषाश्च, वर्गाणां प्रथम तृतीय पञ्चमाः यणश्च अल्पप्राणाः, वर्गाणां प्रथम तृतीय पञ्चमाः यणश्च अल्पप्राणाः, वर्गाणां प्रथम तृतीय पञ्चमाः अनयनश्च अल्पप्राणाः, वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः, वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः, वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः, कादयो मावसानाः स्पर्शाः, कादयो मावसानाः स्पर्शाः, कादयो मावसानाः स्पर्शाः, यणः अन्तस्थाः, यणः अन्तस्थाः, यणः अन्तस्थाः, शलः ऊष्माणः, शलः ऊष्माणः, शलः ऊष्माणः, अचस्वराः, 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 उक्क उक्क इति, इक्क इक्क इति, इक्क कखाभ्यां प्राक्, कखाभ्यां प्राक्, कखाभ्यां प्राक्, अर्धविसर्गसदृशः जिह्वामूलीयः, अर्धविसर्गसदृशः जिह्वामूलीयः, अर्धविसर्गसदृशः जिह्वामूलीयः, उप उप इति, इप इप इति, इप इप इति, पफाभ्यां प्राक्, पफाभ्यां प्राक्, पफाभ्यां प्राक्, अर्धविसर्गसदृशः उपध्मानीयः, अर्धविसर्गसदृशः उपध्मानीयः, अर्धविसर्गसदृशः उपध्मानीयः,
अम अह इति अचः परौ अनुस्वार विसर्गौ अं अह इत्यच परौ अनुस्वार विसर्ग विसर्गौ अम अम अह इत्यच परौ अनुस्वार विसर्गौ सम्यक् सो डोंट वरी एतत् आदौ दीर्घः इति भाति बट इट टेक्स हार्डली सम 5 मिनट्स सो प्लीज प्रैक्टिस डोंट आस्क मी फॉर द मीनिंग ऑफ एनी ऑफ दीज राइट नाउ अस्मिन् अध्याये एतदेव पठ्यते अतः आदौ अर्थस्य विषये चिन्तां विना पठन्तु पठितुं श्रोतुम् अभ्यासम् आदौ कुर्वन्तु अर्थः तु यथा एतम् अध्यायं पठामः तथा ज्ञायत एव अत्र प फ इति फोंट कारणेन सम्यक् नागतम् वस्तुतः उपध्मानीयस्य केषुचित् पुस्तकेषु जिह्वामूलीयः इव लिख्यते समानचिह्नं दृश्यते कदाचित् तु किञ्चित् भेदः एवं लिख्यते अत्र उभयम् उपयोक्तुं शक्यते तत्र उच्चारणस्यैव प्राधान्यं न तु लेखनस्य मौखिकाभ्यासस्य ध्वनिमुद्रणं कोर्स् पेज् मध्ये गत्वा डौन्लोड् कर्तुं शक्यन्ते अत्र यथा मया दर्शितम् अत्र अध्यायः द्वितीयाध्यायः संज्ञाप्रकरणस्य उत्तरार्धः इत्यत्र अनुच्चारणं पारायणम् उभयम् अस्ति अथवा एतत् टिप्पणी अस्ति चेत् अत्र भवतां दूरवाण्यां स्कैनर QR स्कैनर इति सामान्यतः नूतनदूरवाणीषु भवति स्मार्टफोन्स हैव इट तत्र स्कैन क्रियते चेत् समानं तत्र उद्घाट्यते तत्र कोऽपि भेदः नास्ति डाउनलोड क्रियते चेत् स्कैन क्रियते चेत् समानमेव लभ्यते यथा कथञ्चित् उपयोगं कर्तुम् अर्हन्ति